श्रीदुर्गासप्तशती नवमोऽध्यायः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालाम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालाम्। पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। बिभ्राणमिन्दुसकलाभरणं त्रिनेत्र। बिभ्राणमिन्दुसकलाभरणं त्रिनेत्र। मर्धाम्बिके समनिशं वपुराश्रयामि। मर्धाम्बिके समनिशं वपुराश्रयामि। ॐ नमश्चण्डिकायै। ॐ नमश्चण्डिकायै। राजोवाच। राजोवाच। विचित्रमिदमाख्यातं भगवन् भवता मम। विचित्रमिदमाख्यातं भगवन् भवता मम। देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं। देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं। भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच। ऋषिरुवाच। चकार कोपमतुलं रक्तबीजे निपातिते। चकार कोपमतुलं रक्तबीजे निपातिते। शुम्भासुरो निशुम्भश्च हते स्वन्येषु चाहवे। शुम्भासुरो निशुम्भश्च हते स्वन्येषु चाहवे। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन्। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन्। अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनया। अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनया। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः। सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः। निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः। शरवर्षमतीवोग्रं मेघयोरिव वर्षतो। शरवर्षमतीवोग्रं मेघयोरिव वर्षतो। चिच्छेदास्ताञ्छरास्ताभ्यां चण्डिका स्वसरोत्करैः। चिच्छेदास्ताञ्छरास्ताभ्यां चण्डिका स्वसरोत्करैः। ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ। ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ। निशुम्भो निशितं खड्गं चर्म चाताय सुप्रभम्। निशुम्भो निशितं खड्गं चर्म चाताय सुप्रभम्। आताडयन्मूर्धनिसिंहं देव्या वाहनमुत्तमम्। आताडयन्मूर्धनिसिंहं देव्या वाहनमुत्तमम्। ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम्। ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम्। निशुम्भस्यासु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। निशुम्भस्यासु चिच्छेद चर्म चाप्यष्टचन्द्रकम्। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः। छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप सोऽसुरः। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गता। तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गता। कोपाध्मातो निशुम्भोऽथ शूलं जग्राह दानवः। कोपाध्मातो निशुम्भोऽथ शूलं जग्राह दानवः। आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत्। आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत्। आविध्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति। आविध्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति। सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता। सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता। ततः परशुहस्तं तमायन्तं दैत्यपुङ्गवम्। ततः परशुहस्तं तमायन्तं दैत्यपुङ्गवम्। आहत्य देवी बाणौ घैरपातयत भूतले। आहत्य देवी बाणौ घैरपातयत भूतले। तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे। तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे। भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम्। भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम्। सरथस्थस्तथात्युच्चैर्गृहीत परमायुधैः। सरथस्थस्तथात्युच्चैर्गृहीत परमायुधैः। भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः। भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः। तमायान्तं समालोक्य देवी शङ्खमवादयत्। तमायान्तं समालोक्य देवी शङ्खमवादयत्। ज्याशब्दं चापि धनुषश्चकारातीव दुःसहम्। ज्याशब्दं चापि धनुषश्चकारातीव दुःसहम्। पूरयामास ककुभो निजघण्टास्वनेन च। पूरयामास ककुभो निजघण्टास्वनेन च। समस्तदैत्यसैन्यानां तेजोवधविधायिना। समस्तदैत्यसैन्यानां तेजोवधविधायिना। ततः सिंहो महानादैस्त्याजितेभ महामदैः। ततः सिंहो महानादैस्त्याजितेभ महामदैः। पूरयामास गगनं गां तथैव दिशो दश। पूरयामास गगनं गां तथैव दिशो दश। ततः काली समुत्पत्य गगनं क्षमामताडयत्। ततः काली समुत्पत्य गगनं क्षमामताडयत्। कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः। कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः। अट्टाट्टहासमशिवं शिवदूती चकारः। अट्टाट्टहासमशिवं शिवदूती चकारः। तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ। तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ। दुरात्मतिष्ठ तिष्ठेति व्याजहाराम्बिका यदा। दुरात्मतिष्ठ तिष्ठेति व्याजहाराम्बिका यदा। तदा जयेत्यभिहितं देवैराकाशसंस्थितैः। तदा जयेत्यभिहितं देवैराकाशसंस्थितैः। शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा। शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा। आयान्ति वह्निकूटाभासा निरस्ता महोल्कया। आयान्ति वह्निकूटाभासा निरस्ता महोल्कया। सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम्। सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम्। निर्घातनिः स्वनो घोरो जितवानवनीपते। निर्घातनिः स्वनो घोरो जितवानवनीपते। शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्रहिताञ्छरान्। शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्रहिताञ्छरान्। चिच्छेद स्वसरैरुग्रैः शतशोथ सहस्रशः। चिच्छेद स्वसरैरुग्रैः शतशोथ सहस्रशः। ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम्। ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम्। स तदाभिहतो भूमौ मूर्छितो निपपातः। स तदाभिहतो भूमौ मूर्छितो निपपातः। ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः। ततो निशुम्भः सम्प्राप्य चेतनामात्तकान्मुखः। आजघान शरैर्देवीं कालीं केसरिणं तथा। आजघान शरैर्देवीं कालीं केसरिणं तथा। पुनश्च कृत्वा बाहूनामयुतं दनुजेश्वरः। पुनश्च कृत्वा बाहूनामयुतं दनुजेश्वरः। चक्रायुधेन दितिजश्छादयामास चण्डिकाम्। चक्रायुधेन दितिजश्छादयामास चण्डिकाम्। ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी। ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी। चिच्छेदतानि चक्राणि स्वसरैः सायकाश्च तान्। चिच्छेदतानि चक्राणि स्वसरैः सायकाश्च तान्। ततो निशुम्भो वेगेन गदामादाय चण्डिकाम्। ततो निशुम्भो वेगेन गदामादाय चण्डिकाम्। अभ्यधावत वै हन्तुं दैत्यसेना समावृतः। अभ्यधावत वै हन्तुं दैत्यसेना समावृतः। तस्या पतत एवासु गदां चिच्छेद चण्डिका। तस्या पतत एवासु गदां चिच्छेद चण्डिका। खड्गेन सितधारेण स च शूलं समाददे। खड्गेन सितधारेण स च शूलं समाददे। शूलहस्तं समायान्तं निशुम्भममरार्दनम्। शूलहस्तं समायान्तं निशुम्भममरार्दनम्। हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका। हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका। भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः। भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः। महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन्। महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन्। तस्य निष्क्रामतो देवी प्रहस्य स्ववनवत्ततः। तस्य निष्क्रामतो देवी प्रहस्य स्ववनत्ततः। शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि। शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि। ततः सिंहश्च खादोग्रं दंष्ट्राछुण्डशिरोधरान्। ततः सिंहश्च खादोग्रं दंष्ट्राछुण्डशिरोधरान्। असुरांस्तांस्तथा काली शिवदूती तथा परान्। असुरांस्तांस्तथा काली शिवदूती तथा परान्। कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः। कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः। ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः। ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः। माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे। माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे। वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि। वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि। खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः। खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः। वज्रेण चैन्द्रीहस्ताग्र विमुक्तेन तथा परे। वज्रेण चैन्द्रीहस्ताग्र विमुक्तेन तथा परे। केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात्। केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात्। भक्षिताश्चापरे काली शिवदूती मृगाधिपैः। भक्षिताश्चापरे काली शिवदूती मृगाधिपैः। ॐ श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। श्री जगदम्बार्पणमस्तु।